श्रीपरमात्मने गुरुवायुपुराधीशं विष्णुं नारायणं हरिं वासुदेवं जगन्नाथं कृष्णं वन्दे जगद्गुरुं हरिः ओं श्रीगुरुभ्यो नमः हरिः ओं श्रीमन्नारायणीयमुद्वितीयस्कन्दपरिच्छेदमुदवदशकमु विराट् पुरुषोत्पत्ति व्यक् व्यक्तमिदं न किञ्चिदभवत्प्राक् प्राकृतप्रक्षये मायां गुणसाम्यरुद्धविकृतौ त्वय्या लयम् नो मृत्युश्च न रात्रे स्थितिः तत्रैकस्त्वमशिष्यतः किल परानन्दप्रकाशात्मना कालः कर्मगुणाश्च जीवनिवहा विश्वं च कार्यं विभो चिल्लीलारतिमेयुषित्वयि तदा निर्लीनतामाययुः तेषां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मनाधिष्ठताम् नो चेत् किङ्गगनप्रसूनसदृशाम् भूयो भवेत्सम्भवः एवं च द्विपरार्धकालविगता वीक्षांसि वृक्षात्मिकाम् बिभ्राणे त्वयि चुक्षुभे त्रिभुवने भावाय माया स्वयम् मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान्विकास्य विदधुस्तस्यासहायक्रिया माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्ताम् प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता सञ्चोदिता च स्वयम् माया सा खलु बुद्धितत्वमसृजद्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयम् खलु निर्विकल्पमहमित्युद्बोधनिष्पादकः क्रेऽस्मिन् सविकल्पबोधकमहन् तत्त्वं महान् खल्वसौ सम्पुष्टं त्रिगुणैस्तमोति बहुलम् विष्णो भवत्प्रेरणात् सोऽहञ्च त्रिगुणक्रमात्रिविधताम् आसाद्यवैकारिको भूयस्तैजसतामसाविति भवन् आद्येन सत्त्वात्मना देवान् इन्द्रियमानिनो कृतदिशा वातार्कपाश्यश्विनो वह्नेन्द्राच्युतमित्रकान् विधुविधि श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्त्यन्वितम् तच्चान्तःकरणं विभो तव बलात् सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणस्तत्तामसांशात् पुनः तन्मात्रम् नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दाद्योमततः सर्जितविभो स्पर्शम् ततो मारुतम् तस्माद्रूपमतो महोथ च रसम् तोयञ्च गन्धम् महीम् एवम् माधवपूर्वपूर्वकलनाद् आद्याद्यधर्मान्वितम् भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्तथेन्द्रियगणा देवाश्च जाताः पृथक् र्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा त्वं नानाविधसूक्तिभिर्नुतगुणस्तत्त्वान्यमून्याविशन् चेष्टाशक्तिमुदीर्यतानि घटयन् हैरण्यमण्डं यधाः अण्डं तत् खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाः निर्भिन्दन्न कृताश्चतुर्दशजगद्रूपं विराडाह्वयम् साहस्रैः करपादमूर्धनिवहैर्निःशेषजीवात्मको निर्भातोऽसि मरुत्पुराधिपसमाम् त्रायस्व सर्वमयात् श्रीहरये नमः